अवधूत चिंतन श्री गुरुदैव दत्त सर्वांना स्वामी समर्थ मित्रांनो घरातल्या एकोप्यासाठी आज आपल्याला बघायचं आहे श्री स्वामी समर्थांचा ऐक्य मंत्र यमत्रुराण यम शान्तिर्वचनीयमेकं यं ब्रह्मशब्दे शांति शैवायमीशं शिव नित्यवोचन् सतश्री अकालेति च सिच्य सन्त शास्त्रेत केचित् स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एवं प्रभुरद्वितीय स एक एवं प्रभुरद्वितीय यं वैदिकामन्त्ररुष पुराण इन्दं यमं मातरिश्वानमाहु वेदान्तिनो निर्वचनीयमेकं यं ब्रह्मशब्दे विनिर्दिशान्ति शैवायमीशं शिवैत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धंस्तताहं निति बोद्धजैना सतश्री अकालेति चिख्य सन्त शास्त्रेत केचित् कतिचित् स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एवं प्रभुरद्वितीया स एक एवं प्रभुरद्वितीया यं वैदिकान्त्ररुष मातरिश्वानमाहो वेदान्तिनो निर्वचनीयमेकम् यं ब्रह्मशब्दे विनिर्देशान्ति शैवायमीशं शिवैत्यमोचन् यं वै निति बोधैना सतश्री अकालेति च सीख्य सन्त शास्त्रे त केचित् स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स ए एवं प्रभुरद्वितीय स एक एवं प्रभुरद्वितीय यं वैदिका दैवायमीशं शिवैत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धं स्तताहं नितिबोधजैना सतश्री अकालेति च सीख्यसन्त शास्तेत केचित् कतिचित् प्रार्थयन्ते जगदीशितारम् स एक एवं प्रभुरद्वितीय स एक एव यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धंस्तताहं निति बोधजना सतश्री अकालेति च सीच्य सन्त शास्त्रेतके यं प्रार्थयन्ते जगदीशितारं स एक एवं प्रभुरद्वितीयं स एक एवं प्रभुरद्वितीया यं वैदिका निति बोधैना सतश्री अकालेति च सीख्य सन्त शास्त्रेत केचित् स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारम् स एक एवं प्रभुरद्वितीय स एक एवं प्रभुरद्वितीय यं वैदिकामन्त्ररुष पुराण इन्दं यमं मातरिश्वानमौ वेदान्तिनो शिवैत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्तीं बुद्धंस्तदाहं निति बोद्धजैना सतश्री अकालेति चि च सन्त शास्त्रेत केचित् कतिचित्कुमार स्वामीति मा यं प्रार्थयन्ते जगदीशितारं स एक एवं प्रबुरद्वितीयं स एक एवं प्रभुरद्वितीयं यं वैदिकामन्त्ररुष पुराण इन्दम् निर्वचनीयमेकम् यं ब्रह्मशब्दे विनिर्दिशान्ति शैवायमीशं शिवैत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धंस्तताहं निति बोद्धजैन सतश्री अकालेति च शास्तेत सन्त शास्त्रे तेचित् स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एवं प्रभुरद्वितीय स एक एवं प्रभुरा द्वितीय यं वैदिकामन्त्ररुष पुराणा इन्द्रं यमं मातरिश्वानमाहु वेदान्तिनो निर्वचनीयमेकं यं ब्रह्मशब्दे विनिर्दि शैवायमीशं शिवैत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धंस्तताहं निति बोद्धजैना सतश्री अकालेति च सिख्य सन्त स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एवं प्रभुरद्वितीया स एक एवं प्रभुरद्वितीया यं वैदिका शैवायमीशं शिवैत्यवोचन् यं वैष्णव विष्णुरिति स्तुवन्ति बुद्धंस्तताहं निति बोद्धजैन सतश्री अकालेति च सिख्य सन्त शास्त्रेत यं प्रार्थयन्ते जगदीशितारं स एक एवं प्रभुरद्वितीयं स एक एवं प्रभुरद्वितीया यं वैदिकामत्ररुष शैवायमीशं शिवैत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धंस्तताहं निति बोद्धजैना सतश्री अकालेति चिख्य सन्त शास्त्रेत केचित् प्रार्थयन्ते जगदीशितारं स एक एवं प्रभुरद्वितीयं स एक एवं प्रभुरद्वितीया